ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवपञ्चाशत्तमः पाठः अथवा ऊनषष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र अस्माभिः सर्वादौ चौ इति सूत्रं पठितं। तत्र प्राञ्च इत्यस्य शब्दस्य द्वितीया विभक्तेः बहुवचनसिद्ध्यर्थम् अयं तत्र उपक्रमः प्र अच् अस् इत्यत्र यः आरब्धः विगतपाठे तत्र आदौ अचः इत्यस्य सूत्रस्य प्रवृत्त्या लुप्तनकारस्य अञ्चतेः भस्य अकारस्य लोपः कृतः। ततः अवशिष्टः यः चकारः तस्मात् पूर्वं प्र इत्यत्र विद्यमानः यः अकारः तस्य दीर्घार्थं चौ इति सूत्रम् अस्माभिः गतपाठे पठितम्। तत्र लुप्ताकारनकारे अञ्चतौ परे पूर्वस्य अणः दीर्घः स्यात् इति अर्थः दृष्टः। एवञ्च प्रच अस् इत्यवस्थायां प्र इत्यत्र यः अकारः तस्य अकारस्य दीर्घः कृतः प्राच अस् प्राचस् इति रूपद्वयं साधितम्। तत्रैवेदमपि उक्तं यत् यद्यपि सवर्णदीर्घेण एव निर्वाहः अत्र भवितुमर्हति स्म तथापि प्रकृते तत्र इत्थं रीत्या अचः चौ इति सूत्रद्वयेन क्रमेण लोपं दीर्घं च कृत्वैव अत्र रूपं कुतः साधितम् इति चेत् अनयोः द्वयोः सूत्रयोः अपेक्षा प्रतीचः इत्यादिषु भवति। न्याय्यत्वात् सूत्रक्रमानुरोधेन च अत्र अपि तयोः एव प्रवृत्त्या रूपसिद्धिः कृता। तदनन्तरं प्राचः प्राचा प्राग्भ्याम् इत्यादीनि रूपाणि साधितानि। ततः प्रति उपसर्गपूर्वक अञ्च धातोः क्विनि सति तत्र प्रत्यङ् प्रत्यञ्चौ प्रत्यञ्चः प्रत्यञ्चं प्रत्यञ्चौ इति सुटिरूपाणि साधितानि। तत्र उक्तं यत् अचः इति लोपस्य विषये यतोहि अचः इति लोपः यत्र भत्वं भवति तत्रैव प्रवर्तते इति अस्माभिः पठितं। लुप्तनकारस्य अञ्चतेः भस्य अकारस्य लोपः स्यात्। तत्र अन्तरङ्गोऽपि यणः न प्रवर्तते इति उक्तम्। अन्यथा यणः यदि प्रवृत्तिः स्यात् तर्हि अकारः एव न लभ्येत अचः अञ्च इत्यस्य नकारलोपानन्तरं। तस्मात् दीर्घः कस्य वा कर्तव्यः इति चेत् तत्र उक्तम् अकृतव्यूहाः पाणिनीयाः इति परिभाषया प्रकृते वयम् अन्तरङ्गम् अपि यणं न कुर्मः, परन्तु तत्र भाष्ये तु चौ इति आरम्भसामर्थ्यादेव अत्र यण न भवति इति प्रतिपादितम्। अतः तत्र व्याख्यात्रा अकृतव्यूहाः पाणिनीयाः इति परिभाषायाः तत्र उपेक्षा इव दर्शिता, अग्रे अपि दर्शयिष्यते भवतु। ततः प्रतीचा
प्रत्यग्भिः इत्यादीनि रूपाणि नाम सत्यं हलादौ परतः प्रत्यग्भ्यां पृथग्भिः इत्यादीनि रूपाणि यणयुक्तानि च अस्माभिः साधितानि। भसंज्ञायाम् अथवा अजादौ विभक्तौ तु तत्र यण न भवति इत्येव सैद्धान्तिकः विशेषः अत्र दृष्टः। तदनन्तरं विशिष्टः कश्चन शब्दः अस्माभिः चकारान्तः तत्र स्वीकृतः वर्तते अग्रे चिन्तनाय। सः शब्दः अदद्र्यच् इति भवति। तत्र तस्य शब्दस्य सिद्धिः मूलतः वक्तुम् आरब्धवान् ग्रन्थकारः। तत्र मूले उक्तं यत् अमुम् अञ्चति इति विग्रहे अदस् अञ्च् इति स्थिते तत्र अञ्चति इति तत्र गत्यर्थको नाम अञ्चुधातुः गत्यर्थको विभवति, अपि च पूजार्थकः अपि भवति। सद्यः गत्यर्थकस्य धातोः विषये उच्यमानं वर्तते। पूजार्थकः यदा अयं धातुः भवति तदा तु काचित् भिन्ना व्यवस्था अग्रे वक्ष्यते। अतः तत्र सूत्रम् अपि आरब्धम्। सूत्रञ्च इत्थम् अस्माभिः पठितम्। विश्वग्देवयोश्च टेरद्रञ्च तावप्रत्यये इति। प्रकृते सूत्रस्य नाम अस्य सूत्रस्य अर्थः च दृष्टः। अनयोः सर्वनाम्नः च, अनयोः नाम तदेव विश्वक् इति शब्दः, देव इति च शब्दः, अपि च सर्वनामशब्दः कश्चन यदि भवति तर्हि सर्वनाम्नः इत्यतः तस्य अनुवृत्तिः भवति। टिभागः यः भवति अथवा टिः यः भवति तस्य टेः अद्र्यादेशः नाम अद्रि इति आदेशः, इकारान्तः अयम् आदेशः। अद्र्यादेशः स्यात् अप्रत्ययान्ते अञ्चतौ परतः अथवा अञ्चतौ परे, नाम तादृशः अञ्चधातुः परतः भवेत् यस्य अन्ते यः कोऽपि प्रत्ययः न स्यात् इति सूत्रस्य अर्थः दृष्टः। सम्यक्। अस्मिन्नेव अस्यैव सूत्रस्य चर्चावेलायां गतपाठे तत्र व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। तत्र आरम्भादेव अस्य शब्दस्य विषये यद् व्याख्यायाम् उक्तं तद् एकवारं पठामः। अदस् अञ्च् इति स्थिते इति। क्विनि उपपदसमासे सुब्लुकि च सति अदस् अञ्च् इति स्थिते अनिदिताम् इति न लोपे, अनिदितां हलुपुतः याक्ङिति इति सूत्रं पठितं खलु। अनिदिताम् इति न लोपे कृते अदस् अच् इति स्थिते सति इत्यर्थः। विश्वग्देवयोश्च अद्रीति लुप्तप्रथमाकम् अनयोरिति विश्वग्देवशब्दयोः इत्यर्थः। सर्वनाम्नः चकारेण आसर्वनाम्नः इत्यतस्तदनुकर्षात् इति भावः। अप्रत्ययान्त इति सूत्रे अप्रत्ययः इति नित्यम् अश्रूयमाणत्वात् अविद्यमानः प्रत्ययः कुवादिः यस्मात् इति बहुव्रीह्याश्रयणात् इति भावः। अत्र किञ्चित् अवधानं कुर्वन्तु। एषा अन्तिमा पङ्क्तिः गतपाठस्य अन्ते पठिता। अस्याः अग्रे सैद्धान्तिकं प्रयोजनं विशिष्टं किञ्चन वर्तते। नाम प्रकृते अप्रत्यये इत्यस्य अर्थः कः वर्तते, विग्रहः च कः वर्तते। नाम नित्यम् अश्रूयमाणत्वात् अविद्यमानः प्रत्ययः यः क्विबादिः यस्य कदापि श्रवणं न भवति, विहितः यस्मात् अञ्च धातोः, एवं खलु। इत्येवं रीत्या बहुव्रीहिः अत्र आश्रितः वर्तते, अर्थात् अविद्यमानः प्रत्ययः यस्मात्।
इति। सत्याम् अपेक्षायां यदा दलप्रयोजनम् अग्रे चिन्तयिष्यते तत्र गत्वा वयं पुनरपि प्रकृते नाम तत्र अप्रत्यये इत्यस्य कः अर्थः, कः विग्रहः पठितः आसीत् इति पुनरपि स्मर्तुं शक्ष्यामः। परन्तु अत्र विशिष्टा बुद्धिः भवतु विग्रहे। अपि च कीदृशस्य प्रत्ययस्य नाम अश्रूयमाणत्वात् अविद्यमानः प्रत्ययः क्विबादिः, सः सर्वथा यः न तिष्ठत्येव तादृशः अञ्चुधातुः यदा परतः भवति अप्रत्ययान्तावस्थापन्नः तादृशः परतः अपेक्षितः भवति। यथा अत्र अस्ति एव क्विन् अदस् अञ्च् क्विन्, क्विनः सर्वलोपः भवति खलु। अतः सम्यक् इतः अग्रे अस्माभिः पठनीयं वर्तते। एतावान् विषयः गते ऊनषष्टितमे पाठे अस्माकं क्रमे प्रवृत्तः। अधुना तावत् तत्र प्रकरणस्यास्य हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे षष्टितमः पाठः अग्रे आरब्धो भवति। षष्टितमे पाठे अस्मिन् तत्र अग्रिमां पङ्क्तिं व्याख्यायाः वयं सरामः, तत्र प्रविशामो वा। अस्तु, कथयति प्रकृते अदसष्टेः अद्र्यादेशम् उदाहृत्य दर्शयति। एवं खलु। तत्र सूत्रार्थः पठितः एव अस्माभिः। विश्वग्देवयोश्चट्टेरत्रिञ्चतावप्रत्यये अस्य कृते नाम अस्य सूत्रस्य प्रवृत्त्यर्थं यानि निमित्तानि अपेक्षितानि वर्तन्ते तानि सर्वाणि अपि निमित्तानि प्रकृते वर्तन्ते। वा न वा? तेषाञ्च नाम प्रकृते च तत्र अद्रि इति आदेशः कर्तव्यः वर्तते। सम्यक्। तत्र तदेव अदस् इति सर्वनामशब्दः अस्ति अस्माकं पुरतः। ततः परतः अप्रत्ययान्तः अञ्च् इति धातुरपि वर्तते। एवं खलु। तस्य नकारस्य लोपः अपि कृतः वर्तते। अदस् अच् इत्यस्याम् अवस्थायां वयं वर्तामहे। कथयति न उदाहृत्य दर्शयति। किं कथयति? व्याख्याता इङ्गितं करोति अग्रे। अदद्रि अञ्च इति स्थिते, तदुक्तमेव, अदद्रि अञ्च इति स्थिते नाम अनिदिताम् इत्यनेन न लोपोऽपि कृतः। तदेव कथयन् अस्ति पुनः अग्रे। अद्र्यादेशोऽयम् अनिदिताम् इति न लोपे कृते प्रवर्तते। नाम आदौ न लोपः कर्तव्यः। तत्र अनिदितां हलोपतः याः इति न लोपस्य परत्वादिति बोध्यम् इति। नाम तत्र एतच्छास्त्रापेक्षया षष्ठाध्यायस्य तृतीयपादस्य 92तमं सूत्रं भवति। देवयोश्च इत्यादि। अनिदितां हलोपतः या लोपः इति षष्ठाध्यायस्य चतुर्थपादे सूत्रं वर्तते। तत्रापि 24तमं सूत्रम्। अतः परत्वादादौ अत्र न लोपेन भाव्यं भवति च। ततः अदस् इत्यत्र टिभागः कः? अस्। तस्य स्थाने कः आदेशः? अद्रि। केन? विश्वग्देवयोश्च इत्यनेन। अपि च यद्वयम् उदाहरणं पठन्तः स्मः तस्य अर्थः कः? अर्थोऽपि बुद्धौ स्थापनीयः।
अमुम् अञ्चति इत्यर्थः अस्ति तत्र। अमुं प्रति एतं प्रति गच्छति गत्यर्थकः अत्र आदौ स्वीक्रियमाणः वर्तते। अस्तु, अग्रे कथयति। तर्हि का स्थितिः जाता? अदस् इत्यत्र टि नाम अस् इति टिभागः वर्तते। किम् अवशिष्यते? टिभागः यः वर्तते तस्य स्थाने अद्रि इति आदेशं कुर्मः। का स्थितिः लभ्यते? तदेव अद् अद्रि अच् अदद्रि अच् इति स्थितिः लभ्यते। कथयति यणिति। अग्रे कथयति रेफात् इकारस्य इति शेषः। नाम अदद्रि अच् इत्यवस्थायाम् अदद्रि इत्यत्र रेफात् परतः यः इकारः वर्तते तस्य इकारस्य यण् भवति। इको यणचि इत्यनेन य इति आगच्छति। अतः कथयति अदद्र्यच् इत्यतः सुबुत्पत्तिः। नाम यणः अनन्तरम् अदद्र्यच् इति रूपं तत्र उपलभ्यते इति भावः। सम्यक् कथयति इत्यतः सुबुत्पत्तिः नाम तत्र सुबुत्पत्तिः जायते। ततः सुप्रत्ययः भवति तत्र अदद्र्यच् सु हलिङ्गादिना तस्य लोपः स्पष्टः एव अस्ति। अस्याम् अवस्थायां नाम अदद्र्यच् सु इत्यवस्थायां तत्र अस्माभिः अग्रे प्रयोगः नाम सूत्रं नाम अग्रिमा प्रक्रिया अत्र का वर्तते सा तत्प्रक्रियार्थं सूत्रम् अग्रे पठनीयं वर्तते। लक्ष्यं किम् अस्ति? अमुमुयं क्व प्रथमायां विभक्तौ एकवचने अमुमुयं अमुमुयञ्चौ अमुमुयञ्चः प्राङ् प्राञ्चौ प्राञ्चः एवं रीत्या रूपाणि खलु साधितानि। तद्वत् एव अत्र अन्ते नाम निष्पन्नस्य पदस्य अन्ते तद्वदेव ध्वनेः श्रवणं भविष्यति। परन्तु तत्र ततः प्राक् तन्यः काश्चन प्रक्रियाः केचन च विधयः अत्र पठनीयाः वर्तन्ते। अस्तु, तर्हि वयं को स्मः? अदद्र्यच् सु इत्यत्र स्मः। ततः सूत्रम् अत्र आरभ्यते अग्रे अदसोसेर्दादुदोमः इति। वयं पश्यन्तः स्मः सूत्रम् इदं तत्र त्रैपादिकं भवति अथवा असिद्धकाण्डस्थं भवति। अष्टमाध्यायस्य द्वितीयपादस्य 80तमं सूत्रम् इदं भवति। प्राक्तनप्रकरणेषु अथवा अदसोमात् इत्यादि पठनवेलायाम् इदं सूत्रम् अस्माभिः स्मृतम् आसीत्, परन्तु ग्रन्थक्रमानुसारम् अधुना पठ्यमानं वर्तते। सर्वादौ तु अस्य सूत्रस्य पदविभागः पदच्छेदः कथं भवेत् इति जायते जिज्ञासा। तत्र व्याख्याता स्वयमेव स्पष्टं कुर्वन् अस्ति एतं विषयं। नाम अत्र कथं विभागः इति चेत् कथयति अदसः असेः दात् उ दः मः इति छेदः। पश्यन्तु, प्रथमं पदम् अदसः अस्ति, द्वितीयम् असेः इति अस्ति, दात् इति तृतीयं वर्तते, उ इति चतुर्थं, दः इति पञ्चमं, मः इति षष्ठम्। एवं षट्पदानि आहत्य अत्र वर्तन्ते। अदसः इति षष्ठीविभक्तेः एकवचने वर्तते, असेः इत्यपि षष्ठीविभक्तेः एकवचने वर्तते, दात् इति पञ्चमीविभक्तेः एकवचने वर्तते, उ इति तु प्रथमान्तं वर्तते। अत्र प्रथमायाः लोपः जातः वर्तते। दः इति नाम उ इति तत्र नपुंसकलिङ्गे अस्ति, अतः तत्र न श्रूयते, मधु इतिवत् विभक्तिः न श्रूयते। ततः
दः इति द इति शब्दस्य षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। मः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति, तत्र अकारः उच्चारणार्थः वर्तते। एवं रीत्या षट् पदानि अत्र वर्तन्ते। इमानि पदानि पृथक् पृथक् कृत्वा अस्माभिः दृष्टानि, किञ्च तत्र किमित्युच्यते नाम विभक्तिनिर्देशः अपि सामान्यतया विहितः। अन्यः कश्चन विशेषः अत्र यदि स्यात् तर्हि तद् वयम् अग्रे अनुपदमेव द्रक्ष्यामः। भवतु। ततः कथयति अदस इति अवयवषष्ठ्यन्तम्। अदसः इत्यत्र षष्ठी अस्ति इत्युक्तं खलु। स्वयं परिचयं कारयन्नस्ति सूत्रस्थपदानां। नाम अदसः इति अवयवषष्ठ्यन्तं, नाम अत्र अवयवषष्ठी वर्तते। नाम अदस इति शब्दस्य इति अर्थः अस्माकं सविधे अत्र लप्स्यते। अग्रे कथयति असेः इति तद्विशेषणम्। एवं खलु, असेः इति यद्वर्तते तद् अदसः इत्यस्य विशेषणं भवति। कथयति न विद्यते, नाम असेः इत्यस्य विग्रहं प्रदर्शयन्नस्ति। किं न विद्यते सिः यस्य सः असिः। सम्यक्। इदानीम् एषः सिः कः इत्यभिजिज्ञासा जायेत, तस्यापि स्पष्टीकरणं भविष्यति। आम्, आदौ न विद्यते असिः यस्य सः असिः, नाम अदसशब्दः यः वर्तते तस्य खलु विशेषणमिदं किम् असिः। तर्हि अदसशब्दः तादृशः अपेक्षितः यस्मिन् सि न विद्यते, सि न स्यात्। तर्हि दृष्ट्वा सद्यः दृष्ट्वा तु इत्थं भाति, भोः अस्मिन् अदस् इत्यस्मिन् शब्दे सि इति तु क्वापि न दृश्यते। एवं खलु। कथयति नाम एतादृशी जिज्ञासा यदि अस्ति तस्याः अचिरेण परिहारः जायमानः अस्ति अत्रैव। आदौ विग्रहः ज्ञातः, नाम अदसः इत्यस्य यद् विशेषणम् असेः इति तस्य विग्रहः दृष्टः अस्माभिः। न विद्यते सिः यस्य सः असिः। सम्यक्। अग्रे कथयति तस्य नाम असेः कथयति इकारः उच्चारणार्थः। नाम असि इति शब्दे इकारः उच्चारणसौकर्याय स्वीकृतः वर्तते, तावदेव। वस्तुतः न विद्यते स् यस्य इति, नाम स् इत्येव विवक्षितं वर्तते तत्र सि इत्यनेन। सकाररूपं व्यञ्जनमेव विवक्षितं वर्तते। अतः तादृशः अदसशब्दः अपेक्षितः यस्य अदसशब्दस्य सकारः न भवति, नाम सकारस्य प्रकारान्तरेण लोपो वा वर्णान्तरप्राप्तिः वा, नाम तस्मिन् सकारः न स्यात्, तादृशः अदसशब्दः अपेक्षितः। किं कर्तव्यं तत्तु एतेनैव सूत्रेण अग्रे वक्ष्यते। सद्यः निमित्तानां चर्चा क्रियमाणा वर्तते। ततः कथयति दात् इति दिग्योगे पञ्चमी इति। परस्य इति अध्याहार्यम्, अर्थात् दिग्योगपञ्चमी नाम तदेव अन्यारादितरर्थे दिक्छब्दाञ्चूत्रपदाजा हि युक्ते इत्यत्र पठिष्यते सा दिग्योगपञ्चमी कारकेषु। तदिदं पूर्वमपि उक्तं वर्तते। अतः एव तत्कारणादेव तत्र परस्य इति अर्थः लभ्यते। किञ्च तस्याः पञ्चम्याः एतादृशः अर्थः न दिग्योगपञ्चम्यर्थः अत्र स्वीकर्तव्यः। तदर्थम् अस्माभिः परिभाषा अपि पठिता आसीत्। सा च परिभाषा तत्र तस्मादित्युत्तरस्य इति पठिता विस्तरेण तत्र परिभाषाप्रकरणे। सम्यक्। एवं तर्हि अग्रे किं कथयति तदाह न सूत्रार्थं कथयन्नस्ति। अत्र
विशेषेण अनुवृत्त्या अस्माभिः किमपि न स्वीकृतं, यतोहि सूत्रे एव सूत्रार्थः अत्र नाम विद्यते। नाम सूत्रे विद्यमानपदैः एव सूत्रार्थः अत्र नाम पूर्तिं गच्छति। तदाह अदसोऽसान्तस्य इति मूले पश्यामः सूत्रार्थम्। अदसः असान्तस्य नाम अदस इति योऽयं शब्दः तस्य असकारान्तस्य नाम असकारान्तावस्थापन्नः यदा एषः अदस् इति शब्दः भवति तादृशस्य दात् परस्य नाम दकारात् परतः यदा अयं भवति तादृशस्य ऊदूतौ स्तः ऊत् अपि च ऊदूतौ स्तः ऊत् अपि च ऊत् प्रकृते ऊदूतौ नाम द्वौ ऊकारौ एव परिगण्यमानौ स्तः। सम्यक् सम्यक् अत्र प्रथमः उकारः अस्ति, सः परिष्करणीयः किञ्चित्। उदूतौ स्तः इति वक्तव्यम्। एवं खलु अत्र पाठः किञ्चित् भ्रष्टः। उ इत्यस्य स्थाने अत्र उ इति भवतु, नाम ह्रस्वः उकारः भवतु। तत् किमर्थम् एतं परिष्कारं कारयन्नस्मि इति अचिरेण अग्रे स्फुटीभविष्यति। तत्र किम् उक्तम्? उदूतौ स्तः नाम कस्य स्थाने? नाम अदस् यः शब्दः असकारान्तः, तत्र दात् परस्य नाम दात् दकारात् परतः यः वर्तते, कः स्वरः एव लप्स्यते। अदस् इत्यत्र वयं कं पश्यन्तः स्मः? अकारं पश्यन्तः स्मः। कथयति? दात् परस्य उदूतौ स्तः नाम उत् उत् च ऊत् च उदूतौ स्तः। भवन्तः चिन्तयेयुः अयमर्थः कुतः आगतः? उत् अपि स्यात् ऊत् अपि स्यात्। तत्र सूत्रस्य पदच्छेदकरणवेलायां तु तत्र चतुर्थं पदम् उ इति अस्ति विधेयम्। एवं खलु? नाम उ इत्यत्र विधेयवर्णः वर्तते, यस्य विधानं कर्तव्यं वर्तते, सः तु ह्रस्वः श्रूयते। पुनः अत्र विग्रहे उदूतौ नाम उच्च ऊच्च एवं रीत्या विग्रहं कृत्वा द्वयोः उकारयोः ग्रहणम् अत्र कुतः इति चेत् तत्र व्याख्याता कथयिष्यति, अग्रे कथयिष्यति। अत्र कः विग्रहः अस्ति इत्येतस्मिन् विषये कथयिष्यति, अनुपदमेव आगच्छति। सद्यः एतां जिज्ञासां बुद्धौ स्थापयामः। तर्हि किं कथयति? उदूतौ स्तः दस्य मश्च इति नाम दकारः यः वर्तते तस्य स्थाने मकारादेशश्च भवति इति। नाम तस्य अदसशब्दस्य यः दकारः वर्तते तस्य मकारादेशः भवति। अपि च वयं कस्याम् अवस्थायां कं प्रयोगमाश्रित्य एतं विचारं कुर्वन्तः स्मः इति चेत् अदद्र्यच् सु इत्यत्र वयं स्मः। अदद्र्यच् इति कथम् अस्माभिः अदत् अदस् अञ्च तदनन्तरम् अद्र्यादेशः इत्यादिकं कृत्वा कथं लब्धम् इति सर्वं वयं जानीमः। तदपि बुद्धेः एकस्मिन् प्रकोष्ठे भवतु। यतोहि कार्यं तु तत्रैव अस्माभिः कर्तव्यं वर्तते सद्यः अदसोमात् इति सूत्रं पुरस्कृत्य। सम्यक्। ततः अग्रे कथयति व्याख्याता असेः किं दस्य मश्च
इति नाम अधशब्दस्य यः दकारः वर्तते तस्य मकारादेशः भवति इत्यपि विषयः स्पष्टः। उत् ऊत् इति द्वयोः उकारयोः एकः ह्रस्वः अपरः दीर्घः इत्यनयोः ग्रहणं कथं जातम् इति तु अग्रे वक्ष्यति। ततः पूर्वं कानिचन दलप्रयोजनानि कथयन्नस्ति व्याख्याता। सूत्रस्य अधिकतया नाम सूत्रार्थस्य अधिकतया स्पष्टतार्थं यद्यपि मूले इमानि दलप्रयोजनानि नोक्तानि तथापि यदि वयम् अवगमिष्यामः अस्माकम् अग्रे नितान्तं तत्र सारल्यं भविष्यति। कथयति असेः किम् अदस्यति नाम एतत् कार्यं यत् सूत्रेण उक्तं नाम उदादेशः ऊदादेशो वा किञ्च दकारस्य मकारादेशः एवं खलु कार्यद्वयम् एतेन उच्यते उदादेशः ऊदादेशो वा अपि च अदसशब्दस्य यः दकारः तस्य मकारादेशश्च इति कार्यद्वयम् उच्यते। ऊदादेशस्य पृथक्तया परिगणनं कर्तव्यं यदि तर्हि कार्यत्रयम् उच्यते इति वा तत्र वक्तव्यम्। उदादेशः दकारात् परतः विद्यमानस्य अथवा ऊदादेशः दकारात् परतः विद्यमानस्य एव किञ्च तस्य एव अदसशब्दस्य नाम अद इत्यत्र सकाररहितस्य यः दकारः तस्य स्थाने मकारादेशश्च उच्यते। सम्यक् भवतु। तर्हि तत्र अदस्यति इति प्रत्युदाहृतं वर्तते नाम असेः किम् अदस्यति अदस्यति इत्यत्र पश्यन्तु नाम अदसशब्दात् प्रकृते तदेव अमुम् इच्छति अथवा एतादृशे अर्थे क्यच् इत्यादिकं कृत्वा अदस्य इति नामधातुः निर्मीयते ततः अदस्यति इति रूपं निर्मीयते। यथा पुत्रमात्मानम् इच्छति पुत्रमात्मनः इच्छति इत्यादिषु पुत्रीयति इत्यादीनि रूपाणि साधयामः खलु तद्वत्। सम्यक् अस्तु। ततः प्रकृते असिः नास्ति कः अदसशब्दः। असिः अर्थात् तत्र इकारः उच्चारणार्थः अस्ति इत्युक्तम् अर्थात् सकाररहितः नास्ति सकारसहितः एव अस्ति। अतः अदस् इत्यत्र दकारात् परतः यः अकारः अस्ति तस्य उत्तुं न भवति न च दकारस्य मत्वं भवति। असेः इति न कथयति स्म यदि तर्हि अत्रापि दकारात् परतः विद्यमानस्य अकारस्य उत्तुं भवति स्म अपि च दकारस्य मकारः भवति स्म अर्थात् मुत्वं भवति स्म। मकारादेशः उकारादेशः च इति उभयम् अपि भवति स्म। अमुस्यति इति अनिष्टं रूपं भवति स्म। सम्यक् तदिदं न भवेत् इत्येतदर्थम् असेः इत्युक्तं नाम अदसशब्दः सकाररहितः यत्र वर्तते तत्र एव एतत् कार्यं तादृशश्च सकाररहितः अस्माकं सविधे लब्धः एव वर्तते। क्व अदद्र्यच् इत्यत्र अग्रे कथयति दात् इति कुतः उच्यते दात् परस्य इत्युक्तं खलु अदसोसेर् दादुदोमः इत्यत्र दात् इत्युक्तं खलु नाम इदम् उत्वं मत्वं च नाम इदम् उत्वं दकारात् परतः एव भवति इति चेत् तत्र उच्यते अमुया इति एवं खलु। तर्हि प्रकृते कथयति किं कथयति अमुया अत्र अलोन्त्यस्य इति यकारस्य लोपः इति यकारस्य न भवति इति एवं खलु। नाम सूत्रे यदि दात् इति न कथयामः तर्हि कथं सूत्रार्थः इति चेत् अदसः असान्तस्य परस्य न तर्हि परस्य इत्यपि अर्थः न लप्स्यते। अदसः असान्तस्य उदुतौ स्तः दस्यमश्च इति। सम्यक् तर्हि अमुया इत्यत्र अदसशब्दस्य यः अमुया इत्यत्र अदसशब्दे यः यकारः श्रूयते
तत्र अद आ नाम टा तृतीयविभक्तेः एकवचने आ इति श्रूयते। एवं खलु। अद इत्यस्मात् तत्र टाप् प्रत्ययः भवति स्त्रीत्व विवक्षायाम् अदा आ। एवं खलु। आङ्चापः इत्यनेन एत्वं भवति अदे आ। अयादेशः भवति अदय् आ। एवं खलु। तत्र आङ्चापः अजन्तस्त्रीलिङ्गप्रकरणे लतया रमया इत्यादि रूपसाधनवेलायाम् अस्माभिः पठितं खलु सूत्रं किमुच्यते तेन इति चेत् आङि ओसि च परे आबन्तस्य अङ्गस्य एकारः स्यात्। सम्यगेव मया उक्तम्। तर्हि आबन्तं यदङ्गं वर्तते अदा नाम टापः अनन्तरं लब्धं यदङ्गं भवति। एवं किल। नाम अत्र मूलतः का स्थितिः भवति, यद्यपि अग्रे पठिष्यते तथापि दलपरिष्कारार्थं यः विषयः आरब्धः वर्तते सः अत्र उच्यमानः वर्तते। नाम सः ज्ञेयः यदि अमुया इत्यस्य रूपसिद्धिः ज्ञेयः एव खलु। एवं खलु। तर्हि अदस् टा तृतीयविभक्तेः पुनः अदस् आ। तदनन्तरं तत्र त्यदादिनामः अद अ आ पररूपम् अद आ। तदनन्तरं स्त्रीत्वविवक्षायां टाप् आगच्छति अद आ आ नाम प्रातिपदिका टाप् अद अद आ आ सवर्णदीर्घः अदा आ सवर्णदीर्घावस्थायां तत्र आङिचापः इत्यनेन एत्वम् अदे आ अयादेशः अदय् आ इति। इदानीं प्रकृते दकारात् परतः नाम अदय् आ इत्यत्र दकारात् परतः यः अकारः वर्तते तस्य तु उत्वं भवति। दकारस्य मकारोऽपि भवति। परन्तु दात् इति नास्ति तत्र सूत्रे इति चिन्तयन्तु। दात् इति नास्ति तर्हि दकारात् परतः अपेक्षितः इति तत्र निर्बन्धो न भविष्यति। तस्मात् अदसः इति षष्ठीश्रवणेन अलोन्त्यस्य इति परिभाषायाः उपस्थितिः भविष्यति। षष्ठीनिर्दिष्टस्य अन्त्यस्य अलादेशः स्यात्। तर्हि अदय् आ इत्यवस्थायां दकारोत्तरवर्ती यः अकारः तस्य उत्वं न भवति स्म। परन्तु यकारः यः अन्त्यः वर्तते अस्य एव अङ्गभूतः अथवा अस्य एव अवयवभूतः तस्य अन्त्यस्य यकारस्य स्थाने उत्वं भवति स्म। तर्हि का स्थितिः भवति स्म अद उ या दकारस्य मकारादेशश्च अम उ या गुणः अमो क्षन्तव्यः अद उ आ। एवं खलु। गुणः अदो आ दकारस्य मकारः अमो आ अवादेशः अमव आ अमवा इति अनिष्टं रूपं भवति स्म। इति एतादृशी अनिष्टता न प्रसरेत्। तदर्थं तत्र दात् इति पदं सूत्रे पठितं सम्यक्। एवञ्च दात् इति पदप्रयोजनमपि पठितम्। अमुया इत्यत्र तदभावे यः दोषः जायमानः आसीत् सः दोषोऽपि परिष्कृतः अभूत्। सम्यक्। अग्रे कथयति तदेव या शङ्का पूर्वम् उद्भाविता आसीत् यत् उदूतौ इति कुतः उच्यते। कथयति ननु उदूतौ इति कथम् उ इत्यस्य एव श्रवणात्। सूत्रे तु केवलः उ इत्येव श्रूयमाणः वर्तते। तस्मात् एकस्मात् उकारात् उ अपि च उ इति कथं द्वयोः श्रवणं भवति इति चेत् सः विषयः मूले एव स्पष्टीकृतः वर्तते। कथयति मूलं प्रति इङ्गितं करोति उ इति मूले पश्यन्तु उ इति ह्रस्वदीर्घयोः समाहारद्वन्द्वः इति। एवं खलु। तत्रैव व्याख्याता स्पष्टीकरोति नाम कथमत्र समाहारद्वन्द्वः वर्तते इति चेत् तदेव
उश्च ऊश्च तयोः समाहारः इति विग्रहे नाम एवं रीत्या विग्रहं कृत्वा विग्रहे द्वन्द्वे सति नाम द्वन्द्वः क्रियते सुब्लुक् भवति नाम उश्च ऊश्च इति लौकिकविग्रहः अलौकिकविग्रहः कथम् उ सु ऊ सु चार्थे द्वन्द्वः इत्यनेन समासः तत्र समाहारद्वन्द्वविवक्षायां सवर्णदीर्घः भवति नाम समासानन्तरं सुबोधः तु प्रातिपदिकः इत्यनेन सुब्लुक् ततः उ ऊ इति लभ्यते उभयोः सवर्णदीर्घः भवति ऊ इत्येव आयाति सवर्णदीर्घः केन अकस्सवर्णे दीर्घः इत्यनेन सम्यक् ऊ सनपुंसकम् एवं खलु समाहारे नपुंसकत्वं भवति एवं खलु इति नपुंसकत्वे नपुंसकत्वं तस्य भवति नपुंसकत्वं यदि लब्धं तर्हि पूर्वं पठितमस्ति सूत्रमस्माभिः ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन सूत्रेण ह्रस्वत्वं भवति उ इति लभ्यते कथयति ह्रस्वो नपुंसके प्रातिपदिकस्य इति ह्रस्वत्वे कथयति समाहारस्य एकत्वात् एकवचनस्य सोः स्वमोर्नपुंसकात् इति लुक् सुप्रत्ययः आगच्छति तत्र अतः नपुंसकत्वं तु अस्य अस्ति एव अतः स्वमोर्नपुंसकात् इत्यनेन सोर्लुक् भवति तच्च अजन्तनपुंसकलिङ्गप्रकरणे अस्माभिः विस्तरेण पठितमस्ति तर्हि किम् अवशिष्यते उ इति अवशिष्यते उ इति रूपम् इत्यर्थः तर्हि उ इति तत्र लभ्यते सम्यक् इत्यस्ति नाम एवं रीत्या तत्र उदूतौ इति अर्थद्वयं लभ्यते सम्यक् तर्हि अत्र जिज्ञासा भवति यत् कस्य उ इति विधेयः कस्य च ऊ इति विधेयः कस्य स्थाने दातपरतः विद्यमानस्य कस्य स्थाने उ इति विधेयः कस्य च स्थाने ऊ इति विधेयः तज्जिज्ञासायां कथयति व्याख्याता इङ्गितं करोति मूलं प्रति आन्तरतम्यादिति मूलं पश्यामः किमुक्तम् आन्तरतम्यात् ह्रस्वव्यञ्जनयोः ह्रस्वः दीर्घस्य दीर्घः एवं खलु नाम आन्तरतम्यात् आन्तर्यं नाम सादृश्यम् अतः सादृश्यात् आन्तरतम्यात् सदृशतमत्वात् एवं खलु किमुक्तं मूले एव आदुपङ्क्तिं पश्यन्तः भवन्तु आन्तरतम्यात् ह्रस्वव्यञ्जनयोः नाम ह्रस्वः यदि परतः वर्तते अथवा व्यञ्जनं किञ्चन परतः वर्तते तयोः द्वयोः ह्रस्वः दीर्घश्च नाम ह्रस्वः भवति दीर्घश्चापि भवति सम्यक् क्षन्तव्यः आन्तरतम्यात् ह्रस्वव्यञ्जनयोः ह्रस्वः अत्र अर्धविरामं स्थापयन्तु नाम ह्रस्वः यः वर्तते तस्य स्थाने ह्रस्वः उकारः दीर्घः क्षन्तव्यः व्यञ्जनं यद् वर्तते व्यञ्जनम् इत्यस्य अर्धमात्रा भवति खलु व्यञ्जनं यद् वर्तते तस्य स्थाने अपि ह्रस्वः उकारः ततः अग्रे कथयति दीर्घस्य दीर्घः दीर्घः यदि तस्मात् परतः वर्तते दकारात् परतः तस्य स्थाने दीर्घः ऊकारः भवति तच्च क्व भवति इति काचित् चर्चा अस्माभिः तत्र स्थानेन्तरतमः इत्यत्र यत्रानेकविधमान्तर्यं तत्र स्थानतान्तर्यं बलीयः इति परिभाषापठनवेलायां प्रमाणकृतान्तर्यस्य उदाहरणवेलायां अमुभ्याम् अमू इत्यादि रूपसाधनवेलायाम् अयं विषयः पूर्वं विस्तरेण यद्यपि पठितः वर्तते सम्यक् भवन्तः स्मरेयुः तथापि अत्रापि अनुपदं
उदाहरणानि आयास्यन्त्येव। तेषाम् उदाहरणानां रूपसिद्धिः च अस्माभिः आरब्धा एव वर्तते। समीचीनं। ततः अग्रे कथयति। व्याख्याता अस्याः एव पङ्क्तेः स्पष्टीकरणं कुर्वन् अस्ति। अर्धमात्रस्य व्यञ्जनस्य नाम इदानीं नाम दकारात् परतः कश्चन ह्रस्वः स्वरः वर्तते, तस्य स्थाने ह्रस्वः उकारः इति तु युज्यते। भवन्तः तु व्यञ्जनस्य स्थाने अपि ह्रस्वः उकारः भवति इति उच्यमानं इति कथयन्तः सन्ति। भवद्भिः इदम् उच्यमानं वर्तते। तत्र स्पष्टीकरणं करोति। अर्धमात्रस्य व्यञ्जनस्य ईषत् सदृशः मात्रिकः ह्रस्वः उकारः। किञ्चित् वा सदृशः वर्तते, कः? उकारः। उकारः एतस्य तु एका मात्रा भवति, व्यञ्जनस्य तु अर्धमात्रा भवति। अस्तु, पूर्णतया साम्यं नास्ति, किञ्चिद्वा साम्यम् अस्ति। अर्धम् अर्धम् इत्यनयोः मेलनेन एव एकस्य निर्माणं खलु जातम्। अतः अत्र व्यञ्जनमपि स्वीकृतं, व्यञ्जनेन सह अपि मात्रायाः ईषत् सादृश्यं वर्तते, किञ्चित् साम्यं वर्तते। अतः तत्र तन्नाम व्यञ्जनस्य स्थाने अपि अयम् उकारः भवति। कथयति। ह्रस्वस्य तु मात्रिकस्य नाम तत्र अदस् इत्यत्र अद इत्यत्र दकारात् परतः यदि कश्चन ह्रस्वः वर्तते, तस्य तु मात्रिकस्य नाम एकमात्रिकस्य मात्रिकत्वसादृश्यात् नाम एकमात्रिकत्वसादृश्यात् उकारः ह्रस्वः। तत्र तु क्लेशः एव नास्ति, विषयः स्पष्टः एव। अतः उकारः ह्रस्वः एव तत्र भवति। अग्रे दीर्घस्य तु द्विमात्रत्वसादृश्यात् नाम दीर्घः यः वर्तते तस्य तु मात्राद्वयात्मकः कालः भवति। अतः द्विमात्रत्वसादृश्यात् द्विमात्रः ऊकारः इत्यर्थः। स्त्रीलिङ्गे विशिष्य तत्र दृश्यते, तत्र टाप् आगच्छति। अदाभ्यां आ इत्यस्य स्थाने ऊ इति भवति। अदेभ्याम् एवं खलु। क्षन्तव्यम्। अदूभ्यां दकारस्य मत्वम् अमूभ्याम् इत्यादीनि रूपाणि तत्र साधयिष्यन्ते इति चिन्तयामि। अथवा तादृशानि पर्याप्तानि उदाहरणानि सन्ति यत्र दकारात् परतः आकारः लप्स्यते, दकारात् परतः ह्रस्वव्यञ्जनं वा अथवा अर्धमात्रात्वेन वा वर्णस्य श्रवणं भविष्यति, तदानुपदमेव स्पष्टी भविष्यति। सम्यक्। एवञ्च एतावता तत्र अदसोसेर्दादुदोमः इत्यस्य सूत्रस्य अर्थः तत्र स्पष्टतां गतः। समीचीनम्। अधुना तत्र अग्रे अस्माभिः तस्य नाम अदसोसेर्दादुदोमः इति यत् सूत्रं पठितम् अधुनैव अस्माभिः, तस्य सूत्रस्य आरब्धे उदाहरणे प्रवृत्तिः करणीया वर्तते। प्रयोगः अग्रे दर्शितः, व्याख्यात्रा च इङ्गितः। अमुमु यङ् इति मूले पश्यन्तु, अमुमु यङ् इति खलु साधितं। तत्र कथयति। अदद्र्यच् स इति स्थिते, अदद्र्यच् इति अदस् अच् अद्रि आदेशे च सति अच् इति च अञ्च इत्येतस्मात् लब्धं तत्सर्वं वयं जानीमः, पूर्वं विस्तरेण श्रुतं पठितं दृष्टं च वर्तते। अस्तु, कथयति। अदद्र्यच् स इति स्थिते नाम इत्यवस्थायाम् उदिजां सर्वनामस्थाने अधातोः इति नुमि एवं खलु का स्थितिः जायते। अदद्र्यनचस् यदि भ्रमः भवति प्रक्रिया लेखितुं शक्यते पुरतः पुस्तिकायां।
अन्यथा बुद्धिपुस्तिकायामेव विलिख्य स्पष्टीकर्तुं यदि सामर्थ्यम् अस्माकम् अस्ति तर्हि क्लेशः एव नास्ति। अस्तु। आं तर्हि अदद्र्य न च स् इति स्थिते उगिदचाम् इति नुम् तर्हि नुम् विहितः का स्थितिः जाता अदद्र्या न च स् इति हल्ङ्यादिलोपे हल्ङ्याभ्यो दीर्घातुषु पृक्तं हल् इत्यनेन सोर्लोपः अदद्र्यचि नैव नुमपि स्वीकर्तव्यः खलु अदद्र्यनचि कथयति चकारस्य संयोगान्तलोपे चकारः अस्ति तस्य संयोगान्तस्य लोपः इत्यनेन लोपः किमवशिष्टम् अदद्र्यन् इति सिद्धं कथयति नुमो नकारस्य कुन् प्रत्ययस्य कुः इति कुत्वे यथा तदेव युङ् प्राङ् इत्यादिषु यथा कुत्वं कृतं तद्वदत्रापि कस्य स्थाने नुमः यः नकारः कः आगच्छति तस्य स्थाने ङकारः कुत्वेन स्थानसाम्यात् अतः किमायातम् अदद्र्यङ् इति सम्यक् इति स्थिते अदद्र्यङ् इति साधितं खलु इतः परम् इदानीम् अदसोसादेर्धातुदोमः खलु अदसोसेर्धातुदोमः मया अशुद्धम् उच्चार्यमाणमासीत् सूत्रं क्षन्तव्यः अदसोसेर्धातुदोमः इत्यनेन सूत्रेण तत्र यद्विहितं तद् इतः परं भविष्यति। पश्यन्तु कथयति अपि च तस्य अर्थः अपि बुद्धौ अस्ति खलु किमुक्तम् अदसः असान्तस्य धात्परस्य उदुतौ स्तः दस्यमश्च सम्यक् कस्य स्थाने उत्तम कस्य स्थाने च ऊत्वं मात्रासाम्यात् यत्किञ्चित् मात्रासाम्याद् वा तदस्माभिः पठितमस्ति सम्यक्। अस्तु कथयति अदद्र्यङ् इति स्थिते प्रथमदकारस्य मत्वे इति नाम अत्र प्रथमः यः दकारः वर्तते तस्य मत्वं भवति एवं खलु का स्थितिः जाता अमद्र्यङ् इति स्थितिः जाता सम्यक्। अग्रे कथयति तदुत्तरस्य अकारस्य उत्वे नाम ततः अग्रे यः अकारः वर्तते तस्य उत्वं भवति सम्यक्। का स्थितिः जाता अमुद्र्यङ् एवं खलु अमुद्र्यङ् इति लब्धम्। अग्रे द्वितीयदकारस्य मत्वे द्वितीयः दकारः यः वर्तते सोऽपि अदसशब्दस्य एव भागः अस्ति यद्यपि अद्रि इति आदेशः कृतः परन्तु कस्य स्थाने कृतः भवान् कम् अपाकृत्य आगतवान् अदस् इत्यस्य एव अस् इति टिभागम् अपाकृत्य खलु आगतः भवान् वा न वा अतः सः अदसशब्दत्वेन एव परिगणनीयः यतोहि स्थानिवद्भावेन वा कथञ्चित् वा अदस् धर्मः तस्मिन् अस्ति। अतः द्वितीयदकारस्य मत्वे एतावता किमासीत् लब्धम् अमुद्र्यङ् इति खलु तर्हि द्वितीयः दकारः यः वर्तते उकारानन्तरं द इति तस्यापि मत्वं किमायातं तत्र अमु म्रेङ् एवं खलु अमु म ऋ यङ् इति आगतम् अमु म्रेङ् सम्यक्। अग्रे कथयति तदुत्तरस्य रेफस्य उत्वे तस्मात् नाम दकारात् परतः व्यञ्जनं वा भवतु ह्रस्वः स्वरः वा भवतु दीर्घो वा भवतु तेषां स्थाने ह्रस्वः उकारः दीर्घः ऊकारो वा यथा सादृश्यं प्रवर्तते इत्युक्तं खलु। अतः अत्र यत्किञ्चित् साम्यम् उकारेण सह भवति व्यञ्जनस्य नाम द्र्य यस्य मकारस्य यस्य दकारस्य मकारः विहितः म्र्य तत्र मकारानन्तरं यः रेफः वर्तते तस्य स्थाने उत्वं तस्य स्थाने अपि उत्वम्
अतः अमु म उ अमुमु यं एवं खलु रेफस्य उत्वे च कृते अमुमु यं इति रूपम् इति भावः एतावता सिद्धमिदं। तर्हि पश्यन्तु अमुम् अञ्चति यः नाम अमुं प्रति गच्छति यः गतिपूजनयोः इति उक्तं खलु अयं धातुः सः कः भवति अमुमु यं इति भवति। अत्र बहूनि सोपानानि अस्माभिः सिद्धे नाम प्रक्रियायाः पठितानि। यदि क्वचित् भ्रमः स्यात् पुनः श्रुत्वा शृण्वन्तः प्रक्रियामपि लिखन्तः गच्छन्ति यदि स्पष्टता नूनमेव भविष्यति। भवतु नाम वयं तु अग्रे गच्छन्तः स्मः यतोहि अस्माकं विषयः स्पष्टः। अग्रे कथयति प्रक्रियाक्रमस्तु सूत्रपौर्वापर्यज्ञानवतां सुगमः। व्याख्याता कथयन् अस्ति नाम एतावता यः प्रक्रियाक्रमः अत्र उक्तः सः क्रमः तेषां केषां येषां प्रकृते उपयुक्त प्रकृते यानि सूत्राणि उपयुक्तानि अस्माभिः तेषां पौर्वापर्यं सम्यक् जानन्ति एवं खलु नाम इमानि सपादसप्ताध्यायीस्थानि सूत्राणि अदसोसेर्दाद्वमः इति तु तत्र त्रैवादिकं वर्तते। अथवा तेषु सूत्रेषु बाध्यबाधकभावः कस्य पूर्वं प्रवृत्तिः कस्य परं प्रवृत्तिः इत्यादिकं ये एतावता सम्यक्तया शृण्वन्तः अत्र यावत् प्राप्ताः सन्ति एवञ्च सम्यक्तया तेषां सूत्रपौर्वापर्यज्ञानत्वं वर्तते अथवा ज्ञानं वर्तते ते अत्र नाम तेषाम् अयं विषयः तत्र सुगमः वर्तते नाम सरलः वर्तते इति भावः। सम्यक् तर्हि प्रथमा विभक्तिः या तस्याः एकवचने एतावता अस्माभिः इदं रूपं साधितम् अमुमु यं इति। सम्यक् ततः द्विवचने तत्र प्रयोगः भवति। अग्रे क्लेशः नास्ति अमुमु यं एतावत् यदि साधितं तर्हि तु अग्रे तदेव यथा प्राञ्चौ प्राञ्चौ तद्वत् अत्रापि अमुमु यन् नाम तदेव नुमादिकं सर्वापि प्रक्रिया ज्ञाता अग्रे तु क्लेशः नास्ति। कथयति अमुमु यञ्चौ इति नाम मूले प्रथमा विभक्तेः द्विवचनस्य प्रयोगः दत्तः खलु अमुमु यञ्चौ इति। कथयति प्राञ्चौ इति वद्रूपं कथयति उत्वमत्वे पूर्ववत् नाम उत्वमत्वं पूर्ववत् भविष्यति स्थलद्वये नाम अदद्र्य इत्यत्र द इत्यत्र द्र्य इत्यस्य दृ इत्यत्र च एवं खलु। ततः कथयति अमुमु इ अच औ इति स्थिते यण् इति विशेषः यणिति विशेषः इति। अयम् इ कुतः आगतः किञ्च इदं द्विवचनविषये कथयन्नस्ति वा द्विवचने एव कथयन् स्यात्। अस्तु अमुमु इ अर्थात् आम् किमपि नास्ति अद्रि इत्यस्य इकारः अत्र भ्रमः मास्तु पृथक् कृत्य लिखितवान् अस्ति तावदेव अद्रि इति कृतः खलु तस्य इकारः यथा पूर्वमेव अस्ति सर्वं किमपि परिवर्तनं नास्ति। अतः अमुमु इ अच् औ इत्यवस्थायाम् इकारस्य यण् अमुमु य अच् अमुमु यच्
इति मूलतः शब्दः न, यद्यपि मूलतः तु तत्र अदद्र्यच् इति एव भवति। अदद्र्यच् इत्यनेन क्रमेण अपि आगच्छामः यदि औ इति, वस्तुतः सः एव क्रमः, परन्तु अत्र एवमेवम् अस्माभिः पूर्वं पठितम् इति मध्ये आगत्य किञ्चित् वैलक्षण्येन लिखन् अस्ति तावदेव। कथयति इति स्थिते यणिति विशेषः, नाम यण् क्रियते सत्यं, ततः अमुमु यच् इत्यवस्थायाम् अत्र तदेव नुं भवति। अमुमु यनच् औ, तस्य कुन् प्रत्ययस्य कुः इत्यनेन कुत्वं भवति। अमुमु यङ् औ, अमुमु यङ् च औ, नैव, अत्र तु कुन् प्रत्ययस्य कुः इति न भवति खलु। अत्र तु नकारस्य अनुस्वारः, अनुस्वारस्य परसवर्णत्वात् ञकारः लभ्यते। अतः अमुमु यञ्च् औ, अमुमु यञ्चौ इति द्विवचने इदं रूपं लभ्यते। कथयति इति स्थिते यणिति विशेषः, नाम तत् सिद्धम्, अमुमु यञ्चौ इति सिद्धम्। अग्रे कथयति अमुमु यञ्चौ, नैव, अग्रे कथयति अमुमु ईच् इति। अस्तु, तद् अग्रिमः विषयः अस्ति। ततः पूर्वं मूले सुटिपरतः यानि रूपाणि उक्तानि तानि पश्यामः। आम्, द्विवचने साधितम् औ प्रत्ययपरतः अमुमु यञ्चौ, बहुवचने अमुमु अमुमु किम् आसीत्, अदद्र्यच् इत्यस्मात् जसि परतः उत्वमत्वादिकं सर्वं कृत्वा तत्र अमुमु यञ्चः इति रूपं भवति। अमुमु यञ्चस् इति आयाति, सस्य ऋतौ विसर्गे सति अमुमु यञ्चः इति प्रयोगः सिद्धः भवति। अस्तु, इतः अग्रे वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र वैयाकरणसिद्धान्तकौमुद्याः हलन्तपुल्लिङ्गप्रकरणस्यास्य अयं षष्टितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।